नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चपञ्चाशत्तमं दशकं कालीयनर्दनवर्णनम्। अथ वारिणिघोरतरं फनिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिततीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरन्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पिविजृम्भिजला परिमज्जयसि स्मदनुशतकं तटिनी जटितिस्फुटघोषवती अत दिक्षु विदिक्षु परिक्षुभितभ्रमितोदरवारिनिनादभरैः उदगादुदगादुरकातिपतिस्त्वदुपान्तमशान्तरुषान्धमनाः फनशृङ्गसहस्रविनिसृमरज्वलदग्निकणोग्रविशाम्भुतरं पुरतः पणिनं समलोकयथाः बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविशस्वसनोष्मभरः महाभुजकः परिदश्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलितो तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवात् उदगं यतः सजुषा भवता अधिरुह्य ततः फणिराजफनान् ननृते भवता मृदुपादरुचा कलशिञ्चितनूपुरमञ्चुमिलत् करकङ्कणसङ्कुलसङ्क्वणितम् जगृषुः पशुपास्तुदुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगतात्। इति श्रीमन्नारायणीये कालीयनर्दनवर्णनं नाम पञ्चपञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।